अथ श्री विष्णु पंचायुधस्तोत्रम् स्फुरत्सहस्रारशिखातितीव्रम् सुदर्शनं भास्करकोटितुल्यम् सुरद्विषां प्राणविनाशि विष्णोश्चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तम्पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरच्छोणितदिग्धधारां तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात्सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षी शार्ङ्गं सदाहं शरणं प्रपद्ये। इमं हरेः पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि तस्य पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इमं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत्तत्कृतसर्वरक्षः। सचक्रशङ्खं सगदासिशार्ङ्गं पीताम्बरं कौस्तुभवत्सचिह्नं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। इति श्री विष्णु पंचायुधस्तोत्रम् संपूर्णम्।